तत्रवाच्य प्रसिद्धो यः प्रकारे रूपमादिभिः बहुधा व्याकृतस्तोम्येन ततो नेह प्रसन्नते। एतत् उक्तं वा वक्तव्यम्? उपमादिभिः प्रकारे तत्र वाच्यः प्रसिद्धः इति वदति। तत्र वाच्यः प्रसिद्धो यः प्रकारे रूपमादिभिः, उपमा उत्प्रेक्षा रूपकं श्लेषः इत्यादयः अलङ्काराः ये सन्ति तैः वाच्यलक्षणो ध्वनिः निवृतः एव अस्ति। अर्थात् आनन्दवर्धनतः पूर्वतनाः अर्थालङ्कारान् शब्दालङ्कारान् बहु मन्यन्ते, अस्मात् तेषां ग्रन्थानां नाम अपि तथैव काव्यालङ्कारः, काव्यालंकार सूत्र वृत्ति ही, एवं तेषां अलंकारस्य विषये महती श्रद्धा। अस्मात् वक्रोक्तिजीवितं परकालिकं, किन्तु तस्य सिद्धान्तः किञ्चित् भिन्नः अस्ति। सः अर्थालंकारान् अतिक्रम्य वक्रोक्तिप्रकारं प्रदर्शयति। व्यङ्ग्यार्थः अपि वक्रोक्तौ एव अन्तर्भवति इति सः वदति। तत्र प्रधानतया अर्थालङ्कारः वक्रोक्तौ, अतः एषः वदति तत्र वाच्यः प्रसिद्धः प्रकारैरुपमादिभिः बहुधा व्याकृतस्तोम्येन।
यकश्चन अलंकार तत्र कश्चित् व्यंग्यार्थः तिष्ठति किन्तु वाक्यस्य सौन्दर्यं व्यंग्यमुखेन न भवति वाच्यमुखेन भवति तस्मात् अलंकारः इत्युच्यते व्यंग्यमुखेन शोभा भवति चेत् ध्वनिकाव्यं वाच्यमुखेन शोभा भवति चेत् गुणीभूतव्यंग्यम् अलंकारः भवति अलंकारेषु गुणीभूतव्यंग्यं तिष्ठति गुणीभूत व्यंग्य काव्यम इति यदस्ति तत् परिधौ अर्थालंकाराः अपि अन्तर्भवन्ति इत्यर्थः केवलम् अर्थालंकाराः एव गुणीभूत व्यंग्य प्रकारे वर्तन्ते इति न अर्थालंकाराः अपि वर्तन्ते तत्र व्यंग्यार्थः अकिञ्चित्करः वाच्यमुखे मुखेन एव चमत्काराधानः बहुधा व्याकृतः सः अन्ये वामः प्रति वामः प्रवृतिभिः बहुधा व्याख्यातः निरूपितः काव्यलक्ष्मविधायिभिः अन्यैः अर्थात् काव्यलक्ष्मविधायिभिः लक्ष्मणनाम लक्षणं काव्यलक्षणकर्तृभिः पूर्वं बहु व्याख्यातः अस्ति ततो नेह प्रधन्यते तस्मादत्र तस्य विवरणं न क्रियते केवलम् अनूद्यते पुनः यथायोगम् यथायोग योगं केवलम् अनूद्य अत्र वाक्यस्तरीयः ध्वनिः वक्तव्यः इति न ध्वनतीति ध्वनिः इति व्युत्पत्य व्यञ्जकः अर्थः ध्वनिः तत्र लोचनं दृष्टं वा अस्माभिः दृष्टं प्राय न दृष्टं वा तत्र इति व्यंशत्वे सति सत्यपि इत्यर्थः ध्वनेः व्यंशत्वं वाच्यः इति एकः अंशः व्यङ्ग्यः इति अथवा प्रतीयमानः इति एकः अंशः व्यंशत्वे सत्यपि प्रसिद्धा वनिता वदनेन्दूद्यानादि लौकिकः एव इत्यर्थः वनिता वदने वद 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 वदन उद्यान इन्दूरयादि लौकिक एव इत्यर्थः प्रसिद्ध वनितामुखम् उद्यानं चन्द्रः इत्यादिरूपेण अत्र वाच्यार्थः भवति यत्किञ्चित् अलङ्कारः वक्तव्यश्चेत् तथा भवति तस्मात् अयं लौकिकः अस्ति अत्यन्तम् उपमादिभिः प्रकारैः सः व्याकृतः बहुधा इति सङ्गतः प्रकारैः व्याकृतः अन्यैः इति कारिकाभागं काव्य इत्यादिना व्याकृतः अन्यैः इति कारिकायामस्ति तत् सः व्याख्यातवान् काव्यलक्ष्मविधा इति काव्यलक्षणकर्तृभिः व्याख्यातः अन्यैः नाम प्राचीनैः काव्यलक्षणकर्तृभिः शास्त्रकारैः व्याख्यातः तेन नेह प्रतन्यते इति विशेषप्रतिषेधेन शेषाध्वनिज्ञा इति दर्शयति केवलम् इत्यादिना ततो नेह प्रतन्यते अत्र न उच्यते केवलमनूद्यते इत्यादिना किं प्रदर्शयति अत्र विशेषप्रतिषेधः कृतः अर्थात् वाच्यार्थः न उच्यते तर्हि वाच्यः ध्वनिः न उच्यते चेत् शेषस्य अभ्युज्ञा इत्यत्र शेषः अतः अत्र प्रतीयमानलक्षणो ध्वनिः सः इदानीं लक्षणेन व्याख्यातुम् अनुज्ञां प्राप्नोति इत्यर्थः शेषां विशेषतः वाच्याकारकध्वनेः प्रतिषेधेन अत्र ततो नेह प्रतन्यते इति उक्त्या तर्हि प्रतीयमानलक्षणो ध्वनिः व्याख्यायते इति अर्थः फलति
एवं उक्तवान्। इतः परम अग्रिमकारिका प्रदीयमानं पुनरन्यदेव वस्तुस्तिवांशु महाकवीना यत्र प्रसिद्धावयवातिरिक्तं विभाति लावण्यमिवांगनं। अयम श्लोकः बहु प्रसिद्धः ध्वनेः व्याख्याने अयम श्लोकः बहु प्रसिद्धः। पुनः अपि च इत्यस्मिन् अर्थे प्रयुज्यते। पुनः तत्र महाकवीनां वाणीषु प्रदीयमानं अन्यदेव वस्तु महाकवीनां वाणीषु प्रतीयमानं अन्यदेव किञ्चित् वस्तु यत् प्रतीयमानं वस्तु महाकवीनां वाणीषु अस्ति तत् प्रसिद्धावयवातिरिक्तं विभाति प्रसिद्धकाव्यावयवाः ये सन्ति शब्दः अर्थः रीतिः अलङ्कारः इत्यादयः अवयवाः ये सन्ति ततः प्रसिद्धावयव अतिरिक्ततया भाति विभाति अङ्गनासु लावण्यम् इव अङ्गनासु लावण्यं यथा भवति तथा उदाहरणमत्र प्रदत्तमस्ति। दृष्टान्तेन अर्थस्य स्पष्टग्रहणं भवति इति कारणात् दृष्टान्तेन उक्तवान्। दृष्टान्तोऽपि काव्यानुरूपः दृष्टान्तः नैयायिकारय इत्थं न भूय महिषस्य कृष्णवर्णः यथा इत्येव यथा वा पृथिव्याः कृष्णवर्णः यथा एवं किमपि उदाहरणं दत्तम् अनुरूपमुदाहरणं प्रदत्तम् आनन्दवर्धनाचार्ये। तत्र साहित्यदर्पणस्य लक्ष्मीव्याख्याने कश्चन श्लोकः अस्ति मरहट्टवधूकुचाभः इत्यस्ति खलु तस्य श्लोकः नान्द्री पयोदर इवाति तरां प्रकाशः नो गुर्जरी स्तन इवाति तरां निगूढः। अर्थो गिराम् अपिहितः पिहितश्च कश्चित् सौभाग्यमेति मरहस्य वधूकुचाभः। व्यङ्ग्यार्थस्य महत्त्वं तत्र वर्णितं दृष्टान्तेनैव वर्णितम् अनुरूपः दृष्टान्तः। सहृदयानाम् अयं मार्गः शिष्यानाम् एवं मार्गः न अत्र अस्य विवरणं करोति। तर्हि ते अत्यन्तं शुष्काः मरपत्तवधूकुचापः इति कुचशब्दोत्पादनेव कम्पन्ते। अरे हर्षामर्षभयोद्वेगैः मुक्तः मम प्रियः इति भगवान् उक्तः। कुचात् किमर्थं भीतिः तव भीतिः अनुभूयते? तर्हि भवान् तत्त्वः नास्ति, शास्त्रं पठतु, न्यायशास्त्रं त्यजतु। सत्यं यदि कुतः स्थला इति वक्तुं बिभेति तर्हि कः पाकः त्वया प्राप् जरन्नयायिकः अकुतो वयः स्यादिति वेदान्त प्रतीयमानं पुनः अन्यदेव वाच्याद्वस्तु अस्ति वाणीषु महाकवि महाकवीनां वाणीषु महाकवयः के इति अग्रे विवरणम् महाकवीनां व्यासकालिदासप्रभृतीनाम् इत्यर्थः। महाकवीनां वाणीषु काव्यरूपवाणीषु इत्यर्थः। वाणीषु नाम यत्किञ्चित् वाणीषु न, काव्यरूपासु वाणीषु अन्यदेव वस्तु अस्ति अन्यदेव
ईदृशस्य शब्दस्य अर्थस्य विवरणम् अग्रे करिष्यते। अन्यदेव वस्तु अस्ति तत् सहृदये सुप्रसिद्धम् प्रसिद्धेभ्यः अलङ्कारे प्रसिद्धेभ्यः अलङ्कृतेभ्यः प्रतीतेभ्यः वा अवयवेभ्यः व्यतिरिक्तत्वेन प्रकाशते लावण्यम् इव अङ्गना। सा काव्यस्य अवयवाः अलङ्कृता भवन्ति, ते शब्दार्थमयाः अवयवाः, ते सर्वेषामेव प्रतीयन्ते, तेभ्यः व्यतिरिक्तत्वेन प्रकाशते, भिन्नतया एव पृथक्तया एव प्रकाशते, अन्यदेव तद्वस्तु। उपमया स्पष्टीकरोति अङ्गना तु लावण्यं यथा तथा, अङ्गना तु लावण्यं प्रसिद्धं लोके, पुरुषेषोऽपि वस्तुतः लावण्यमस्ति, तथापि अङ्गनानां लावण्यं प्रसिद्धं किमर्थं न ज्ञायते। पुरुषेषोऽपि लावण्यं नास्ति इति पुरुषाः ब्रूयुः, स्त्रियः न वदन्ति। अस्मिन् पुरुषे लावण्यं नास्ति, एषः पुरुषः सुन्दरः नास्ति इति पुरुषवाक्यं स्यात्, स्त्रीवाक्यं तथा न भवति। तस्मात् कदाचित् स्त्री एव काव्यं करोति चेत् पुरुषवर्णनाधिक्यं तत्र भवति। किन्तु अद्यतन महिला या सन्ति सा किन्तु महिलानां या पीडा अस्ति समाजे, तां पीडाम् अधिकृत्य किमपि किमपि कुर्वन्ति। व्यतिरिक्तत्वेन प्रकाशते लावण्यम् अङ्गनासु इव, लावण्यशब्दस्यापि अर्थं लोचनकारः विवरणम्। लावण्यं तत् लोचनव्याख्याने सम्यगस्ति इति कारणात् अहमपि अत्र सम्यक् वक्तुं न इच्छामि। यथा अङ्गनासु लावण्यं पृथं निर्वर्ण्यमानं निखिलावयव व्यतिरेकि किमपि अन्यदेव सहृदयालोचनामृतं तत्त्वान्तरं तद्वदेव सः अर्थः। यथा अङ्गनासु, अङ्गना इति शब्देनैव ज्ञायते, तत्र सुष्ठुशब्दापि प्रयुक्तः। अङ्गना नाम शोभनानि अङ्गानि यस्याः अस्ति सा अङ्गना भवति। या काचित् महिलानाम् अङ्गना शोभनानि अङ्गानि यस्याः अस्ति सा एव। अङ्गना तु लावण्यं पृथक् निर्वर्ण्यमानं, पृथक् एव दृश्यमानं, पृथक् अवलोक्यमानं, ये प्रसिद्धावयवाः हस्तः मुखम् इत्यादयः प्रसिद्धावयवाः ये सन्ति देहे, ततः पृथक्तया निर्वर्ण्यमानं निखिलावयव व्यतिरेकि सकलावयवतः भिन्न। हस्तः एव लावण्यमिति न उच्यते, मुखमेव लावण्यमिति न उच्यते। किमपि अन्यदेव सहृदय आलोचनामृतं भवति, सहृदयाः यदा आलोचनं कुर्वन्ति तदा तत् अमृतं भवति। तादृशं किमपि अन्यत् वस्तु काव्ये महाकवीनां वाणीषु विद्यते। तत्र एकमापातमधुरम् अन्यदालोचनामृतम् इति सङ्गीतम् अपि साहित्यं सरस्वत्या धनद्वयम्। एकम् आपातमधुरं सङ्गीतम्, आपातमधुरम् अन्यत् आलोचनामृतम्, अन्यत् यदा आलोचनं क्रियते तदा अमृतं भवति। प्राचीनः श्लोकः, कस्य श्लोकः इति अस्ति नास्ति, प्राचीनः श्लोकः अस्माकं साहित्यशास्त्रसम्प्रदाये प्रवहति। सङ्गीतमपि साहित्यं सरस्वत्या स्तनद्वयम्। एक
एकम आपात मधुरम, आपाततः मधुरम संगीतम नाम आलोचने परम किमपि न तिष्ठति। तो श्रवण काले तो भवति समाप्त, अन्यद् आलोचना अमृतम्। अलंकारिका कीदृशा जगत ग्राम प्रख्यम निज रसभरा सारयति। तद्वदेव सोऽर्थः, तत्वान्तरं किमपि तदस्ति तद्वत् अर्थः, विज्ञार्थः अपि तादृशः। प्रसिद्धावयवाः काव्यस्य शब्दार्थादयः सन्ति, ततः भिन्नः एव कश्चिदर्थः अयम् इति वक्तुं भूमिकाम् इत्थं कृतवान् आनन्दवर्धनः। पश्यामः अस्य विवरणं लोचनकारः करोति। अन्यदेव वस्तु इति पुनः शब्रो वाच्यात् विशेषद्योतकः पुनः। सत्यम्, कर्णः श्रेष्ठः धनुर्धारी, पुनः अर्जुनस्तु एवमुच्यते चेत् पुनश्च बुधः अर्जुनस्य किञ्चित् वैशिष्ट्यं प्रदर्शयति। पुनः अन्यदेव वस्तु पुनश्च बुधः वाच्यात् विशेषद्योतकः, वाच्यात् भिन्नः अयमिति भेदप्रदर्शकः, तद्व्यतिरिक्तं सारभूतञ्च इत्यर्थः। वाच्यात् भिन्नं सारभूतञ्च इत्यर्थः, वाक्यात् भिन्नं नाम तर्हि यत्किञ्चित् स्यात्। तथा वाच्यात् पृथक् तत् पुनः सारभूतं तद्वस्तु। महाकवीनाम् इति बहुवचनम् अशेष विषयव्यापकत्वम् आह। महाकवीनां वाणीषु इति कथनेन महाकवयः ये सन्ति तेषां सर्वेषां काव्येषु एतद् वस्तु व्यापकमस्ति, व्यापकतया अस्ति इति लक्ष्यते। केवलं कश्चित् कवि व्यङ्ग्यार्थं स्वीकृतवान् काव्ये इति न, सर्वे महाकवयः स्वीकृतवन्तः इति फलति। महाकवीनां महाकवेः इति न। एतत् अभिधास्यमान एतत् अभिधास्यमान प्रतीयमानानुप्राणित काव्य निर्माण निपुण प्रतिभा भाजनत्वेन एव महाकवि व्यपदेशो भवति इति भावः। सत्यम्, एतत् अभिधास्यमानम् अग्रे प्रतिपादयिष्यमाणं यद् वस्तु व्यङ्ग्यरूपं वस्तु अस्ति, तद् व्यङ्ग्यार्थ अनुप्राणितं काव्यं कर्तुं ये समर्थाः ते महाकविपदभाजनानि इति फलति। महाकवीनां वाणीषु एतद्वस्तु प्रसिद्धम् अर्थात् ते ये ईदृशव्यङ्ग्यमुखेन काव्यं कर्तुं समर्थाः ते महाकवयः इति गणयितुं युक्ताः। प्रतीयमान अनुप्राणितं यत् काव्यम्, अनुप्राणितं नाम तेन अत्यन्ततया जीवितभूतम्। तादृशं काव्यं यदस्ति तस्य निर्माणे निपुणा प्रतिभा या अस्ति तया प्रतिभया युक्ताः तादृशप्रतिभाभाजनत्वेन महाकवि व्यपदेशः भवति। तादृशप्रतिभाशालित्वमस्ति चेत् महाकविः इति व्यवहारः विद्यते। सत्यमस्ति, व्यङ्ग्यार्थप्रतिपादनसमर्थः महाकवित्वम् अर्हति। यत्किञ्चित् कथयति चेत् महाकवित्वं न भवति। पुनः केवलं वाच्यायमानं वाक्यं तत् पण्डितानां वाक्यं भवति, कवीनां न। कविः क्रान्तदर्शी इति यत्किञ्चित् अर्थं भूमीकृत्य अन्यदेव कथयेत्। परोक्षप्रिया इव हि देवा, बृहदारण्यकस्य मन्त्रस्य व्याख्याने शङ्कराचार्ये भाष्ये उक्तम्,
देवा इंद्र बृहस्पति इत्यादि साक्षादभिधानं नैच्छन्ति तर्हि किं वृत्रस्य हन्ता इत्यादि परोक्ष शब्द प्रयोगम इच्छन्ति परोक्ष प्रिया इव हि देवा कवीनाम अयम मार्ग साक्षात् उच्यते चेत् तत् नान्द्री पयोधर युवादितरां प्रकाश यत् एवं विधम् अस्ति तद्भाति पुनः वाच्य व्यंग्यमुखेन यावान् अर्थः प्रतिपादयितुं शक्यः तावान् अर्थः वाच्येन प्रतिपादयितुं न शक्यः कश्चित् स्वकीय जीवनस्य दुःस्थितिं कथयति निवेदयति भगवान् मम जीवन काव्यं पुष्पेण लिखति इति मया चिन्तितं किन्तु सः कंटकेन लिखितवान् वाच्येन कथयति इदानीं यादृशः अर्थः ध्वन्यन्ते ते अर्थाः अन्यदेव इति वक्तव्यम् तो हि श्रोतुः प्रतिभानुसारेण नैके व्यङ्ग्यार्थाः स्फुरन्ति यः व्यङ्ग्यप्रपञ्चः अस्ति यतः वाच्येन स्पृष्टुं न शक्यः यदि स्पृश्यते तर्हि तस्य मूल्यं चमत्कारस्य अवगतो भवति आनन्दवर्धनाचार्य कीदृश यत् एवं विधम् अस्ति तद् भाति एवं विधं यदस्ति तद् भाति ईदृशम् उत्कृष्टं यदस्ति तद्वस्तु तद्वस्तु वस्तुशब्दप्रयोगे एव अस्ति यथार्थतया यदस्ति तत् वस्तुशब्दवाच्यं भवति यथार्थतया यत् सद्रूपेण लक्ष्यते अस्माकं तद् वस्तुशब्दवाच्यं तत् एवं विधं वस्तुतः वर्तमानं यद् वस्तु तद् तद् भाति न हि अत्यन्तम् अपथः भानम् उपपन्नम् अत्यन्तम् असद् वस्तु यदस्ति वन्द्यापुत्रप्रभृति वस्तु तद् न भाति वन्द्यापुत्रः कुत्रचित् भाति वा न भाति रजताद्यदिन अत्यन्तम् असद्भाति लोचनकारैः बहु सम्यक् उक्तम् केचन अद्वैतिनायिका अन्ये अन्ये किञ्चित् रक्तनेत्रं कृतवन्तः लोचनकाराणां पुरस्तात् सा उक्तुं सामर्थ्यं न रजताद्यपि अत्यन्तम् असत् न भाति शुक्तिका दृष्टा रजतम् अनुभूतम् तर्हि तत्र तत् असत्वा रजतम् असत्ये न प्रतीयेत इति अद्वैतन एव कथयति असत्ये न प्रतीयेत यदि असदो अपि प्रतीयते तत् इति उच्यते तर्हि वन्ध्यापुत्रः प्रतीयेत लोचनकारैः सम्यक् विचारे उक्तमस्ति रजतादि अपि यदि अत्यन्तम् असत् तर्हि न भाति अनेन किं साधयति अनेन सत्त्वप्रयुक्तं तावद् भानम् इति भानात् सत्त्वम् अवगम्यते महाकवीनां वाणी तु तादृशं वस्तु भाति इत्युक्तं कारिकायां सत्त्वप्रयुक्तं तावद् भानम् यत्किञ्चित् वस्तु प्रतीतिः सत्त्वप्रयुक्ता भवति यदि वस्तु नास्ति तर्हि न प्रतीयते सत्त्वप्रयुक्तं वस्तुनः दर्शनम् इति वस्तुनः अस्तित्वम् अवलम्ब्य एव वस्तुनः प्रतीतिः भवति स
तत्व प्रयुक्तम तावत भान इति कृत्वा भान सत्वम अवगम्यते। रजतम यद दृष्टम शुक्तिकाया तत् येन केनचित् रूपेण अस्ति पूर्व स्मृति रूपेण वा संस्कार रूपेण वा येन केनचित् रूपेण अस्ति अतः भाति असत् न भाति असत् भाति इति पक्षं ये स्वीकुर्वन्ति ते उपहता कृपणा तेषां गृहे वन्ध्या पुत्रा विलसे न ज्ञायते। एवं भाना सत्वम अवगम्यते महाकवीनां वाणीषु भाति तर्हि तदस्ति। तेन यद् भाति तदस्ति तथा तेन किं जातं यद् भाति तदस्ति तथा इति उक्तं भवति। तेन अयं प्रयोगार्थः सिद्धम् तेन अयम प्रयोगार्थः प्रयोगार्थः नाम निष्कृष्ट रूपेण अस्माभिः निश्चितः ईदृश रूपेण वक्तुं शक्या अर्थः। एवं वाक्य विन्यास प्रयोगेन वक्तुं अर्हः अर्थः प्रयोगार्थः प्रयोगार्थः इत्थं प्रसिद्धं वाच्यं धर्मी प्रतीयमानेन व्यतिरिक्तेन तद्वत् तथा भासमानत्वात् लावण्योपेत अंगनांगवत् प्रसिद्धं यद् वाच्यम् अस्ति वाच्यरूपं प्रसिद्धं यदस्ति बहुधा व्याकृतस्तोन्यैः ततोनेन प्रगम्यते इति वाच्यरूपी व्यङ्ग्यवस्तु न वाच्यरूपी ध्वनिवस्तु तत्तु धर्मी गुणी धर्मी प्रतीयमानेन व्यतिरिक्तेन तत्वत् प्रतीयमानं तद् वाच्यात् भिन्नं यदस्ति तेन किं भवति तद्वत् भवति तद्वत् भवति नाम तद्युक्तं भवति। प्रसिद्धं वाच्यं यदस्ति तत् प्रतीयमान अर्थयुक्तं भवति। किमर्थं तथा भासमानत्वात् तथा भासते भासते नाम मिथ्या दृश्यते इति न अर्थः अत्र दृश्यते इत्यस्मिन् अर्थे तथा दृश्यमानत्वात् लावण्योपेत अङ्गनाङ्गवत् लावण्ययुक्तम् अङ्गनायाः अङ्गं यथा लावण्य अत्र अङ्गनायाः अङ्गं धर्मी धर्मी तद् अङ्गं लावण्येन युक्तमस्ति किन्तु तत् लावण्यम् अङ्गतः पृथक् इति किञ्चित् हेतुं निरूप्य प्रदर्शयति श्लोकस्य अर्थः। प्रसिद्धशब्दस्य सर्वप्रतीतत्वम् अलङ्कृतत्वञ्च अर्थः यत्तत् यत् प्रसिद्धावयवातिरिक्तं प्रसिद्धशब्दस्य कः अर्थः सर्वप्रतीतत्वं सर्वैः यत् प्रतीयते तत् प्रसिद्धं प्रतीतं सर्वप्रतीतत्वम् अलङ्कृतत्वञ्च अर्थः अलङ्कृतत्वं यत्किञ्चित् अलङ्कारयुक्तं प्रसिद्धं सत्यं यतोहि प्रसिद्धाः अलङ्कारा आनन्दवर्धनाचार्यपर्यन्तं साहित्यशास्त्रे प्रसिद्धाः अलङ्कारः यत्तत् इति सर्वनामसमुदायश्च सर्वनामसमुदाय चमत्कारतारता प्रकटीकरणार्थम् अव्यपदेश्यत्वम् अन्योन्यसंवलनाकृतञ्च अव्यतिरेकभ्रमं दृष्टान्तदार्ष्टान्तिकयोर्दर्शयति। प्रतीयमानम् अन्यदेव वस्तु महाकवीनां वाणीषु यदस्ति तत्
अंगनासु लावण्यम इव भाति यत्तदोहो अन्नया तस्य किं महत्वम् इति प्रदर्शयेत्। यत्तत् इति सर्वनाम समुदाय, सर्वनाम समुदाय अयं किं करोति, दृष्टांत दार्शनिकयोः अव्यतिरेक भ्रमं दर्शयति। अव्यतिरेक भ्रमः नाम अव्यतिरेकः नाम अभेदः, अभेदस्य भ्रमं दर्शयति। सत्यम् का लावण्या लावण्यम अंगनानाम अंगेषु अस्ति तत् अंगतः पृथक् नास्ति खलु इति भ्रमः प्रथमं भवति। ध्वनिः नास्ति इति प्रतिपादयतां मनसि अपि वाच्यार्थात् व्यङ्ग्यार्थः पृथक् नास्ति खलु इत्येव भ्रमः। एवं भ्रमे सत्यपि यथा वाच्यार्थ यथा अंगनानाम अंगतः लावण्यं पृथक् तथा वाच्यतः प्रसिद्धतः व्यङ्ग्यार्थः पृथगेव इति प्रदर्शनम् अत्र विवक्षितमस्ति। अव्यतिरेकभ्रमश्च किमर्थं जायते, अन्योन्यसंवलनाश्रितः अयम् अव्यतिरेकभ्रमः। अन्योन्यसंवलना नाम अन्योन्यसम्मिश्रणम्, अन्योन्यसम्मिश्रणम् अन्योन्यसंवलना इति उच्यते। अन्योन्यसम्मिश्रणे किं जातम्, एतौ द्वौ अर्थौ पृथक् न स्याताम् इति भ्रमः। तत् दृष्टान्ते दार्शनिके च प्रदर्शे सर्वनामसमुदायः चमत्कारसारताप्रकटीकरणार्थम्, यह व्यंग्यार्थ अस्ति सः काव्ये परम चमत्कारकारी इति प्रदर्शना। यथा लावण्य यथा लावण्यम अंगानानाम अंगानानाम अंगानाम पारभूततया अस्ति अस्वाद स्थानम अस्ति तद्वत् इदं प्रतीयमानं वस्तु कवीनां वाणीषु अत्यंत साररूपेण तिष्ठति। पुनः अव्यपदेश्यत्वं दर्शयितुम् अपि अव्यव्यपदेश्यत्वमपि प्रदर्शयति। अव्यव्यपदेश्यत्वं नाम तत् वाच्यार्थेन प्रतिपादयितुं न शक्यम्। इदानीं मया किञ्चित् वाक्यमुक्तं, मम जीवनं पुष्पेण लेखि लिखति भगवान् इति मया चिन्तितं, किन्तु मज्जीवनकाव्यं सः कण्टकेन लिखितम्। अत्र यः व्यङ्ग्यप्रपञ्चः स्थितः वाच्येन तथा स्प्रष्टुं न शक्यते। यदा वाच्येन स्पृश्यते चमत्कारः अपगच्छति, हास्योक्तिषु अस्माभिः ज्ञायते। हास्योक्तौ उक्तायां सत्यां केचित् व्यङ्ग्यार्थम् अवगन्तुम् अक्षमा, किमुक्तं किमुक्तं भवता इति यदा पृच्छन्ति तदा सर्वमेव भग्नं भवति। यदा स्वयं प्रतीतिः जायते तदा हासः चमत्कारः सम्यक् अनुभूयते। तद् वक्तुं न शब्देन यदा स्पृश्यते चमत्कारः न तिष्ठति। चमत् नाम किमुच्यते, स्पार्किङ्ग्। अव्यव्यपदेश्यत्वम् अन्योन्यसंवरणाकृतं च अव्यतिरेकभ्रमं च दृष्टान्तदार्शनिकयोः दर्शयति। दृष्टान्ते दार्शनिके च एवम् अभेदभ्रमः जायते इति दर्शयति। अभेदभ्रमेण ग्रस्ताः ध्वनि अभाववादिनः, तस्मात् तादृशमेव दृष्टान्तम् उपस्थापितम्। सम्यग् एतच्च किमपि इत्यादिना व्याचष्टि, किमपि किमपि अन्यदेव
इति वृत्तिभागे किमपि इदानीं लोचनकारः लावण्यस्य अर्थं दर्शयति. लावण्यं हि नाम अवयवसंस्थानाभिव्यङ्ग्यम् अविर व्यङ्ग्यम् अवयवव्यतिरिक्तं धर्मान्तरम् एव. लावण्यं नाम अस्मद्देह अवयवसंस्थानम्, अवयवानां संस्थानं नाम अवयवानां स्ट्रक्चर् संयोजन एन स्ट्रक्चर् उत्पत्ति संस्थान. तथा अंगांगसंस्थानेन अभिव्यंग्यम्, किंतु तदवयव व्यतिरिक्तमेव धर्मांतरम्, न च अवयवानामेव निर्दोषता वा भूषणयोगो वा लावण्यम्. अवयवानां निर्दोषता एव न लावण्यम्. देहस्य अवयवेषु दोषा नास्ति इति कारण दोषाभावः लावण्यरूपेण स्वीक्रियते इति वक्तुं न शक्यते. तर्हि वेदे वेदान्तिभिः अविद्यायाः अभावार्थमेव प्रयासः क्रियते. अविद्या यदा निर्गच्छति तदा ब्रह्म स्वयं लभ्यते, तिष्ठति. एवं दोषः यदा दूरं गच्छति तदा लावण्यं तिष्ठति इति वक्तुं न शक्यम्. भूषणयोगो वा न लावण्यम्. भूषणयोगः अलङ्काराणां संयोजनं देहे क्रियते चेत् लावण्यं, यदि न पृथङ् निर्वर्ण्यमान प्राणादि रोषशून्य शरीरावयव योगिन्याम् अपि अपि अलङ्कृतायामपि लावण्यशून्यायम् इति व्यवहार. पृथक् निर्वर्ण्यमान प्राणादि रोषशून्य शरीरावयव योगिनी, प्राणादि रोषशून्यावयवयुक्ता काचित् महिला, प्राणादि दोषः नास्ति, प्राणत्वादि दोषः नास्ति. अथवा एकं चक्षुः कन्याकुमारीम् अन्यत् चक्षुः चीनादेशं च पश्यति इत्यपि नास्ति. अथवा एकं चक्षुः भूलोकम् अन्यत् चक्षुः अन्तरिक्षलोकम् ईदृशदोषः अपि नास्ति. निर्दोषावयववत्याम् अपि अलङ्कृतायाम् अपि अलङ्कृतास्ति, नानास्वर्णालङ्कारैर्वा अन्यान्य अलङ्कारैर्वा अलङ्कृतापि अस्ति, तथापि लावण्यशून्या इयम् इति सहृदयाः व्यवहरन्ति. बह्व्यः क्रियः तथा दृश्यन्ते, तथा दोषः न दृष्टः, किन्तु एषा सुन्दरी इति वक्तुं न शक्यते. लावण्यशून्यायम् अतकारभूतायामपि कस्यांश्चित् लावण्यामृतचन्द्रिकायम् इति सहृदयानां व्यवहारः. अतकारभूता काचित् तथा अवयवे अङ्गाङ्गेषु दोषः नास्ति इत्यपि नास्ति, अलङ्कारः सम्यक् कृतः इत्यपि नास्ति. निराभरणसुन्दरी इति वाक्यमस्ति खलु, निराभरणसुन्दरी तथा नास्ति. अवतथा भूतायामपि कस्यांश्चित् एषा लावण्यामृतचन्द्रिका इति सहृदयानां व्यवहारः दृश्यते. एतेन किमुक्तं तेन, केवलं देहावयवः न लावण्यं, देहस्य निर्दोषता वा न लावण्यम्, देहस्य भूषणसंयोगो वा न लावण्यम्. तर्हि निर्दुष्टं व्याकरणशुद्धं वाक्यमेव न काव्यम्. यत्किञ्चित् अलङ्काराः सन्ति चेदपि तावता एव काव्यात्मा न पूरितः.
एवं पर्यायतः प्रदर्शयति। लावण्यम इति शब्दः वस्तुतः लवणस्य इत चमत्करण रूपं कर्म अस्ति, तस्य लावण्यम इति लावण्य इति शब्द लवणम इति शब्दः अस्ति। लवणम लवणम भवन्तः दृष्टवन्तः स्युः समुद्रे यदा तस्य निर्माणं भवति समुद्रतीरे पार्श्वे तदा लवणस्य यः खण्डः भवति बृहत् किञ्चित् बृहत् खण्डः भवति तद् भवन्तः पश्यन्तु तस्मिन् खण्डे सूर्यातपः यदा पतति तदा तत् लवणम् एवं शैनी भवति प्रकाशयुक्तं भवति। पूर्वम् एवं पृच्छामः चेत् न भाति एवं देहे लावण्यं नाम तथा तदेव लावण्यं लावण्यमिति प्रयोगः अत्र कृतः। लवणस्य भावः लावण्यं तत् लावण्यम् अत्र लक्षणया उच्यते। ततः परं लावण्यं सौन्दर्यम् इति अस्मिन् अर्थे प्रसिद्धं जातम्। लावण्यवति लावण्यं नाम सौन्दर्यम्। कश्चित् उक्तवान् अहम् इदानीमपि स्मरामि किमर्थं लावण्यम् इति उच्यते इति चेत् स्वेदः यदा भवति देहे तत् लावण्य अर्थात् लवणरुचि समन्वितं भवति इति कारणात् लावण्यम् इति कश्चित् उक्तवान्। किन्तु लावण्यस्य अर्थः भिन्नः एव। अत्र हिंदी व्याख्याने कश्चित् श्लोकः प्रदत्तः प्रसिद्धः अयं श्लोकः मुक्तापलेषु छायायाः सरलत्वमिव अन्तरा प्रतिभाति यदङ्गेषु स लावण्यमि भवति। मुक्ताफलेषु छायाया अर्थात् कान्ते छाया नाम कान्तिः यथा सरलत्वं सरलत्वं नाम नक्षत्रं पश्यामश्चेत् एवं भवति खलु नक्षत्रम् तदेव सरलत्वम्। मुक्ताफलेषु सूर्यातपः तु यत्किञ्चित् प्रकाशः यदा पतति तदा मुक्ताफलेषु किञ्चिदेव सरति इव अनुभवः भवति। सरलत्वम् इव अन्तरा नाम अन्तः मध्ये सरलत्वम् इव यद् अङ्गेषु यत् प्रतिभाति अङ्गेषु यत् प्रतिभाति सरलत्वम् इव तत् लावण्यम्। प्रतिभाति यदङ्गेषु तद् लावण्यमिवोच्य एषा कारिका किञ्चित् परिष्कृता कारिका मया उक्ता यः अर्थः अस्ति तत् सः तृणमूल काङ्ग्रेस् तृणतः आगतः मूलतः आगतः ननु लावण्यं तावत् व्यतिरिक्तं प्रथितम् प्रतीयमानं किं तदित्येव न जानीमः दूरे तु व्यतिरेकप्रसाय। कश्चित् इदानीं शङ्कते लावण्यं तावत् व्यतिरिक्तं प्रथितं लावण्यं तु पृथक् इत्येव प्रथितं प्रसिद्धमस्ति लोके किन्तु प्रतीयमानं वस्तु इति त्वया सम्प्रति यदुच्यते तत् किमित्येव वयं न जानीमः पुनः वाच्या तद् भिन्नम् इति तु दूरे स्थितं किं तत् इत्येव न ज्ञायते। तस्मात् भवद्भिः यत् उक्तमिदानीं तत् सम्यक् नास्ति।
प्रतीयमानं किं तद् इत्येव न जानीमः। दूरे तु व्यतिरेक प्रथ भेद कथा तु दूरे स्थित विज्ञार्थ भिन्नमेति प्रतिपादनं परं दूरे स्थित तथा भासमानत्वं असिद्धो हेतुः इति आशंका तथा भासते इति हेतु प्रदत्ता सा हेतु सम्यक् नास्ति। महाकवीनां वाणीषु भाति उपमापदस्ति इति हेतुः आशंक्य सही अर्थः इत्यादिना स्वरूपं तस्य अभिधत्ते अत्र कार्य अत्र वृत्तिभागे सही अर्थः सर्वेषु च इत्यादिना व्यतिरेक प्रथां साधयिष्यति। सर्वेषु कुत्र सर्वेषु वृत्तिभागे सत्यं सत्यं सर्वेषु च इत्यादिना व्यतिरेक प्रथां साधयिष्यति भेद प्रसिद्धिमेव साधयति प्रथाना प्रसिद्धिः इत्यर्थः। तत्र प्रतीयमानस्य तावत् द्वौ भेदौ लौकिकः काव्यव्यापकपारैकगोचरश्चेत् लौकिकः यः स्वशब्दवाच्यतां कदाचित् अधिशेते स च विधि निषेधादि अनेकप्रकारः वस्तुशब्देन उच्यते सोऽपि द्विविधः परं पश्यामः। प्रतीयमानः अर्थः अपि लौकिकः काव्यव्यापारैकगोचरः इति द्विविधः तत्र वस्तुध्वनिः अलङ्कारध्वनिश्च लौकिकः शब्देन उच्यते यतो हि सः कदाचित् वाच्यताम् अधिशेते मुखचन्द्रो विराजते ओ मुखं चन्द्रवत् शोभते इति अर्थः अस्ति सः मुखवत् चन्द्रः चन्द्रवत् मुखं शोभते इति वाचार्थेनापि वक्तुं शक्यः अर्थः अन्यशब्दविन्यासेन किन्तु काव्यव्यापकारैकगोचरः यः अर्थः प्रतीयमानः रसरूपी अर्थः सः कदाचिदपि वाच्यतां न अधिशेते स्वशब्दवाच्यतां कदाचिदपि न अधिशेते। शृङ्गारादिः अर्थः वाच्यार्थेन वक्तुं नैव शक्यः Thank you.